ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 23 श्लोका 9। अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं स रूप्यगिरिम् आप्य महत्समाजे अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं स रूप्यगिरिमाप्य महत्समाजे अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं स रूप्यगिरिमाप्य महत्समाजे निःशङ्कम् अङ्ककृतवल्लभम् निःशङ्कमङ्ककृतवल्लभम् अङ्गजारीं तं शङ्करं परिहसन् उमया अभिषेपे तं शङ्करं परिहसन्नुमयाभिषेपे निःशङ्कमङ्ककृतवल्लभमङ्गजारिं तं शङ्करं परिहसन्नुमयाभिषेपे अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं स रूप्यगिरिमाप्य महत्समाजे निःशङ्कमङ्ककृतवल्लभमङ्गजारिं तं शङ्करं परिहसन्नुमयाभिषेपे अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं स रूप्यगिरिमाप्य महत्समाजे निःशङ्कमङ्ककृतवल्लभमङ्गजारिं तं शङ्करं परिहसन्नुमयाभिषेपे अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं स रूप्यगिरिमाप्य महत्समाजे निःशङ्कमङ्ककृतवल्लभमङ्गजारिं तं शङ्करं परिहसन्नुमयाभिषेपे अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं स रूप्यगिरिमाप्य महत्समाजे निःशङ्कमङ्ककृतवल्लभमङ्गजारिं तं शङ्करं परिहसन्नुमयाभिषेपे।